अक्षरब्रह्मरूपत्वम् अक्षरब्रह्मरूपत्वम् अक्षरब्रह्मरूपत्वं स्वस्यात्मनि विभावयेत् स्वस्यात्मनि विभावयेत् स्वस्यात्मनि विभावयेत् कुर्याच्च मानसीं पूजां कुर्याच्च मानसीं पूजां कुर्याच्च मानसीं पूजां शान्त एकाग्रचेतसा शान्त एकाग्रचेतसा शान्त एकाग्रचेतसा अक्षरब्रह्मरूपत्वं स्वस्यात्मनि विभावयेत् कुर्याच्च मानसीं पूजां शान्त एकाग्रचेतसा अक्षरब्रह्मरूपत्वं स्वस्यात्मनि विभावयेत् कुर्याच्च मानसीं पूजां शान्त एकाग्रचेतसा अक्षरब्रह्मरूपत्वं स्वस्यात्मनि विभावयेत् कुर्याच्च मानसीं पूजां शान्त एकाग्रचेतसा।